हरे कृष्ण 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 हरे हरे राम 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 हरे हरे। आदरणीयः गुरवः माननीयाः अतिथयः विद्वांसः मातरः भ्रातरः च नमस्कारः सर्वेभ्यः मम सादरं नमस्कारः। अद्य अस्माकं संस्कृतेः दिव्यानां पर्वाणां मध्ये एकं पवित्रं पर्व अस्ति श्रीमद्भगवद्गीता जयन्ती। अद्यैव दिने कुरुक्षेत्रस्य धर्मभूमौ भगवान् श्रीकृष्णेन अर्जुनाय अमृतरूपा गीता उपदेशः प्रदत्ता आसीत्। प्रारम्भिकं मन्त्रम् ॐ पार्थाय प्रतिबोधितं भगवता नारायणेन स्वयं व्यासेन ग्रथितां पुराणमुनिना मध्ये महाभारतम् अद्वैतामृतवर्षिणीं भगवतीम् अष्टादशाध्यायिनीम् अम्ब त्वामनुसन्दधामि भगवत गीते भवद्वेषिणीम्। श्रीमद् भगवद गीता न केवलं भारतस्य किन्तु समग्रस्य जगतः मार्गदर्शिका नीतिग्रन्थः आत्मानवेशनस्य च मूलम् अस्ति। यत्र यत्र मनुष्यः संशयेन पीडितः भवति यत्र यत्र दुःखेन अवसन्नः भवति तत्र तत्र गीता सूर्यवत् प्रकाशं ददाति। गीता मनुष्यं केवलं धर्ममार्गे न नयति अपि तु कथं युध्येत कथं कर्म कुर्यात् कथं दुःखं सहेत एतानि सर्वाणि प्रश्नान् साधु समीचीनैः उत्तरैः प्रदर्शयति। युद्धभूमौ अर्जुनः मोहेन क्लिष्टः संशयेन व्याकुलः कर्तव्यस्य विस्मृतः आसीत्। सर्वे वयं जीवनस्य युद्धभूमिषु एवं विषादम् अनुभवन्ति। तस्मिन् समये भगवता उक्तं कर्मण्येवाधिकारस्ते मा फलेषु कदाचन मा कर्मफलहेतुर्भुर्मा ते संगोऽस्त्व कर्मणि। अर्थात हे मानव तव अधिकारः केवलं कर्मणि अस्ति न तु फलम् अपेक्षितव्यम्। यदि मनुष्यः कर्मं न कृत्वा केवलं फलस्य कल्पनां करोति तदा दुःखम् अवश्यं भवति। पाषाणस्य अस्य भागे वयं चिन्तयामः किं कारणेन 5,000 वर्षाणि व्यतीतानि अपि गीता अद्यावधि जीवति। कारणं तत्र नैतिकता अस्ति तत्र मानसशुद्धिः अस्ति तत्र कर्मणा जगत्परिवर्तनम् इति सिद्धान्तः अस्ति तत्र अनासक्त्या इति अलौकिकं विज्ञानम् अस्ति तत्र धैर्येण जीवनम् इति मन्त्रः अस्ति। भगवता स्पष्टम् उक्तम् उद्धरेदात्मनात्मानं नात्मानमवसादयेत् आत्मैव ह्यात्मनो बन्धुरात्मैव रिपुरात्मनः। अर्थात मनुष्य स्वस्यैव मित्रं भवति स्वस्यैव शत्रुः। यदि मनः जितं भवति तर्हि सर्वं जगत् जितं भवेत्। धर्मः इति शब्दः केवलं पूजा अर्चना रूपेण भविष्यति। धर्मः अस्माकं कर्तव्यः उत्तरदायित्वं मानवता नैतिकता सत्यनिष्ठा अभयत्वं च। गीता धर्मस्य लक्षणं प्रदर्शयति। अभयं सत्त्वसंशुद्धि ज्ञानयोग व्यवस्थितिः दानं दमश्च यज्ञश्च स्वाध्यायस्तपाजवम्। अर्थात यह मनुष्यः अभयेन शुद्धेन मनसा दानेन तपसा च युक्तः भवति स एव धार्मिकः इति कथ्यते। भगवद्गीता युवानां कृते अमूल्यः रत्नकोशः। अद्यतन समाजे तनावः प्रतियोगिता भयरूपाणां समस्याः अधिकाः। एतादृशेषु क्षणेषु गीता वदति सुखदुःखे सम्यक् कृत्वा लाभालाभौ जयाजयौ समत्वम् एव सफलजीवनस्य मूलम्। अस्माकं कर्म अध्ययनं व्यवसायः सर्वत्र गीता मनसि स्थितुं युक्ता। भगवद्गीता भगवान् अवदत् न जायते म्रियते वा कदाचित् नायं भूत्वा भविता न भूयः अजो नित्यः शाश्वतोऽयं पुराणो न हन्यते हन्यमाने शरीरे। अर्थात आत्मा न कदापि म्रियते। देहस्य विनाशः अस्ति परन्तु आत्मा अजरः
अमरः नित्यः च। एषा भारतसंस्कृतेः महान् दानं जीवनस्य सत्यं मृत्योः रहस्यं पुनर्जन्मस्य तत्त्वं च स्पष्टं भवति। अद्य विश्वे अनेकाः युद्धानि द्वेषः शत्रुता भेदभावः च दृश्यन्ते। गीता सर्वेषां कृते एकमेव मन्त्रं ददाति, विश्वशान्तिः सह अस्तित्वं कर्मयोगः अनासक्त्या च। यदि प्रत्येकः मनुष्यः गीतादर्शनेन चिन्तयेत् तर्हि पुत्रवत् सर्वेभ्यः प्रेम, मातृवत् सर्वेभ्यः करुणा, बन्धुवत् सर्वेभ्यः सहानुभूतिः च उत्पद्यते। अन्ते वयं स्मरामः, यत्र योगेश्वरः कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीविजयो भूति ध्रुवा नीतिर्मतिर्मम। अर्थात यत्र कृष्णः यत्र धर्मः यत्र सत्यं तत्रैव विजयः तत्रैव यशः तत्रैव प्रकाशः इत्यनेन पवित्रदिने सर्वेभ्यः गीता जयन्ती शुभाशयाः। हरिः ओम्। धन्यवाद।